ॐ श्रीकृष्णपरब्रह्मणे नमः ॐ शुक्लां भरदरं विष्णुं ससिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपसान्तये ॐ अखण्डमण्डलाकारं व्याप्तं येन चराचरं तत्पदं दर्शितं येन तस्मै श्रीगुरवे नमः कृष्णं कमलपत्राक्षं पुण्यश्रवणकीर्तनं वासुदेवं जगद्योनिं नौमि नारायणं हरिं ॐ व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे नमो वैब्रह्मनिधये वासिष्ठाय नमो नमः ॐ नारायणं नमस्कृत्यं नरं शैव देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत् ॐ श्रीकृष्णपरब्रह्मणे नमः श्रीमद्भगवद्गीता तृतीयोऽध्यायः कर्मयोगः अर्जुनं वाचा जायसी कर्मणस्ते मता बुद्धिर्जनार्धना तत् किं कर्मणि घोरे मां नियोजयसि केशवा व्यामिश्रेणेव वाक्येन बुद्धिं मोहयसीव मे तदेकं वद निश्चित्या येन श्रेयोहमाप्नुयां श्रीभगवानुवाचा लोकेस्मिन्द्विविधा विविधानिष्टा पुरा प्रोक्तामया नघा ज्ञानयोगेन साङ्ख्यानां कर्मयोगेन योगिनां न कर्मणामनारम्भात् नैष्कर्म्यं पुरुषोस्नुते न च सन्यस्यनादेव सिद्धिं समधिगच्छति न हि कश्चित् क्षणमपि जातुतिष्ठत्यकर्मकृत् कार्यते ह्यवसः कर्म सर्वः प्रकृतिजैः कर्मेन्द्रियाणि संयम्य य आस्ते मनसा स्मरन् इन्द्रियार्थान् विमूढात्मा मिथ्याचारः स उच्यते यस्त्विन्द्रियाणि मनसा नियम्यारभतेऽर्जुना कर्मेन्द्रियैकर्मयोगम् असक्तः स विशिष्यते नियतं कुरु कर्मत्वं कर्म ज्ञायोह्यकर्मणः ज्ञार्थात् कर्मणोऽन्यत्र लोकोऽयं कर्मबन्धनः तदर्थं कर्म कौन्तेया मुक्तसङ्गः समाचर सह यज्ञा प्रजासृष्ट्वा पुरोवाचा प्रजापतिः अनेन प्रसविष्यध्वं एषवोऽस्त्ष्टकामदुक् देवान् भावयतानेन ते देवा भावयन्तु नः परस्परं भावयन्तः श्रेयः परमवाप्स्यता इष्टान् भोगान् हि वो देव दास्यन्ते यज्ञभाविताः तैर्दत्थानप्रधायिभ्यो यो भुक्तेस्तेन एव सः यज्ञशिष्टासिनः सन्तो मुच्यन्ते सर्वकिल्बिषैः भुञ्जते ते पापा ये पचन्त्यात्मकारणात् अन्नाद्भवन्ति भूतानि पर्जन्याद्धन्नसम्भवः यज्ञाद्भवति पर्जन्यो यज्ञः कर्म समुद्भवः कर्म ब्रह्मोद्भवं विद्धि ब्रह्माक्षरसमुद्भवम् तस्मात् सर्वगतं ब्रह्मा नित्यं यज्ञे प्रतिष्ठितं एवं प्रवर्तितं चक्रं नानुवर्तयतीह यः अघायुरिन्द्रियारामो मोघं पार्थस जीवति यस्त्वात्मरतिरेव स्यात् आत्मतृप्तश्च मानवः आत्मन्येव च सन्तुष्टः तस्य कार्यं न विद्यते नैव तस्य कृतेनार्थो नाकृतेनेह कश्चन न चास्य सर्वभूतेषु कश्चिद्धर्थव्यपाश्रयः तस्मादसक्त कार्यं कर्म असक्तो ह्याचरन् कर्म परमाप्नोति पूरुषः कर्मणैव हि संसिद्धिम् आस्तिता जनकादयः लोकसङ्ग्रहमेवापि सम्पश्यन्कर्तुमर्हसि यद्यदाचरति श्रेष्ठः तत्तदेवेतरो जनः स यत्प्रमाणं कुरुते लोकस्तदनुवर्तते न मे पार्थास्ति कर्तव्यं त्रिषु लोकेषु किञ्चन नानवाप्तमवाप्तव्यं वर्तयेव च कर्मणि यदि ह्यहं न वर्तेयं जातुकर्मण्य तं धृतः मम वर्त्मानुवर् ते मनुष्याः पार्थसर्वसः उत्सीदेयुरिमे लोकाः न कुर्यां कर्म चेदहम् सङ्करस्य च कर्ता स्याम् उपहन्यामि मा प्रजाः सक्ताः कर्मण्यविद्वांसो यथा कुर्वन्ति भारता कुर्याद्विद्वांस्तथासक्तः चिकीर्षुर्लोकसङ्ग्रहं न बुद्धिभेदं जनयेत् अज्ञानां कर्मसङ्गिनां जोशयेत् विद्वान् युक्तः समाचरन् प्रकृतेः क्रियमाणानि गुणैः कर्माणि सर्वसः अहङ्कारविमूढात्मा कर्ताहमिति मन्यते तत्त्ववित्तु महाबाहो गुणाकर्मविभागयोः गुणागुणेषु वर्तन्ता इति मत्वा न सज्जते प्रकृतिर्गुणसम्मूढाः सज्जन्ते गुणकर्मसु तान् कृत्स्नविदो मन्धान् कृत्स्नविन्न विचालयेत् मयि सर्वाणि कर्माणि सन्नस्याध्यात्मचेतसा निराशिर्निर्ममो भूत्वा युद्धस्वविगतस्वरः ये मे मतमिदं नित्यम् अनुतिष्ठन्ति मानवाः श्रद्धावन्तो न सूयन्तो मुच्यन्ते तेऽपि कर्मभिः ये त्वेतदभ्यसूयन्तो नानुतिष्ठन्ति मे मतं सर्वज्ञानविमूढान्स्तान् विद्धिनष्टा न चेतसः सदृशचेष्टते स्वस्याः प्रकृतेर्ज्ञानवानपि प्रकृतिं यान्ति भूतानि निग्रहः किं करिष्यति इन्द्रियस्तेन्द्रियस्यार्थे रागद्वेषौ व्यवस्थितौ तयोर्नवसमागच्छेत् तौ ह्यस्य परिपन्थिनौ विगुणः परधर्मात् स्वनुष्ठितात् स्वधर्मे निधनं श्रेयः परधर्मो भहावहः अर्जुनं वाच अत केन प्रयुक्तोऽयं पापं चरति पूरुषः अनिच्छन्नपि वार्ष्णेया भलादिवनियोजितः श्रीभगवानुवाच कामयेश क्रोध एष रजोगुणसमुद्भवः महासनो महापाप्मा विद्येनमिह वैरिणं धूमेनाव्रियते वह्निः यथा धर्षो मलेन च यतोल्भेनावृतो गर्भः तथाथेनेदमावृतम् आवृतं ज्ञानमेतेन ज्ञानिनो नित्यवैरिणा कामरूपेण कौन्तेया दुष्पूरेण नलेन च इन्द्रियाणि मनोबुद्धिः अस्याधिष्ठानमुच्यते एतैर्विमोहयत्येषा ज्ञानमावृत्य देहिनं तस्मात् त्वमिन्द्रियाण्याधौ नियम्यभरधर्षभा पाप्मानं प्रजहिह्येनं ज्ञानविज्ञाननाशनम् इन्द्रियाणि पराण्याहोः इन्द्रियेभ्यः परं मनः मनसस्तु परा बुद्धिः यो बुद्धे परतस्तु सः एवं बुद्धे परं भूत्वा संस्तभ्यात्मानमात्मना जहिशत्रुं महाबाहो कामरूपं दुरासदम् ॐ तत्सत् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे कर्मयोगो नाम तृतीयोऽध्यायः सर्वं श्रीकृष्णार्पणमस्तु